पञ्चमोऽध्यायः। ॐ भूः, ॐ भुवः, ॐ स्वः। हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वाशन्तमया गिरिशन्ता विचाकशीः। जामेखुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रतां कुरु माहितोऽसीः पुरुषं जगत। शिवेन वचसा त्वा गिरिशच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असत। अद्य वोचदधिवक्ता प्रथमो दैव्यो भिखक। महेश्च सर्वाञ्जं भयं सर्वांश्च जातु धान्यो धराचीः परासुव। असौ यस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः। ये चैनघोरुद्रा अभितो दिक्षुश्रिताः सहस्रशो वेदाग्गुहेण ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अद्रसरान्नद्रसरान्नुदहार्जः सद्रष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो ये अस्य सत्वानो हन्तेभ्यो करान्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्म्योर्ज्यां मा। याश्च ते हस्त इखवः पराता भगवो वप। विजन्दनुः कवर्धिनो विशल्यो बाणवाम् उत। अनेशन्नस्य जा इखव आभुरस्य निखङ्गदेः। जाते हेतिर्मीदुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् व्रणक्तु विश्वतः। अथो ज इखुदिस्तवारे अस्मान् निदेहितं मा। अवतत्यधनुष्वग्गुं सहस्राक्षशते खुदे। निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे। उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने। मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मा। मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वरीर्हविमान्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। सपिञ्जराय त्वीक्षीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः। नमो बभ्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः। सूतायान्त्यै वनानां पतये नमः। नमो रोहिताय स्थपतये वृक्ष। वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्क्रेतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजायवृक्षाणां पतये नमो नम उच्चैर्गोखाय क्रन्दयते पतीनां पतये नमः। नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः। नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः। स्रकायिभ्यो जिगागुषद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विक्रेन्तानां पतये नमः। नम उष्णीक्षिणे गिरिचराय कुलोञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमः। नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः। नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविद्यान्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रिगोहतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः। नमः शभ्यः शपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय चे कुमते च नमो रसवाय च वामनाय च नमो बृहते च वरकीयसे च नमो वृद्धाय च समृद्धे च नमोग्राय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय।